ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाभावो शृणु मे परममुचः यतेऽहं प्रीयमाणाय वक्ष्यामि काम्या ने मे विदुःसुरगणा प्रभवन्नमहर्षया अहमादिदेवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यन्तमशमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशोषः भवन्ति भावा भूतानां मत्तैव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनुस्तथा मद्भावा मानसा जाता येषां लोकाय महाप्रजाः एता विभूतिं योगञ्च मम यो भित्तितत्वतः स्वविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभो मत्तः सर्व प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राण बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सतयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मां उपयान्ति ते तेषामेवानुकम्पार्थ महमज्ञानजन्तमः नाशयाम्यात्मभावस्तो ज्ञानदीपेन भास्वदा अर्जुनवाच परं ब्रह्म परं धाम पवित्रं परं भवान् पूर्वकं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वामृगः सर्वे देवर्षिनारदसदा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतदं मन्ये यन्मां वदसि केशव नहि ते भगवन्व्यक्तिं विदुर्देवानदानवाः स्वमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पदे वक्तुमर्हसेषण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकानिमांस्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिस्त्वां सदा परिचिन्तयन् केषु भाविषु चिन्तयोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिञ्च जनार्दन कत भूयः कथय तृप्तिः शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतकुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च आदित्यानामहं विष्णु ज्योतिषामरविरंशमान् मरीचिर्मृतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्योषो यक्षरक्षसाम वसूनां पावकश्चास्मि मेरुष्यकर्णामहं प्रोदसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्द सरसामपि सागराः महर्षिणां रघुरहं गिरामस्मेकमक्षरं यज्ञानां च यज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां जनार्दः गन्धर्वाणां चित्रतः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक प्रजनश्चास्मि कन्दर्पस् सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमस्संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामश्चस्त्रभृतामहं यक्षाणां कर्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणाम् अधिनन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादप्रवर्तामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वस्सामासिकस्य च अहमेवाक्षयकालो दाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहमुद्भवश्च भविष्यतां कीर्तिर्षीर्वाक्च नारीणां स्मृतिर्मेधास्तुतिः क्षमा बृहत्सामतासाम्नं गायत्रीछन्दसामं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाग्रः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनां व्यासः कवीनां शनाकविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञातवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यान् मया भूतं चराचरं नान्योऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशप्रोक्तो विभूतेर्विस्तृतो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजंशसम्भवम् अथवा बहुनैतेन किन्यातेन तमार्जुन विष्टभ्याहमिदं कृत्न मेकांशेन स्थितो जगत् ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। हरे नमः हरे नमः हरे नमः।